ఎనభై ఐదవ శ్లోకం వరకు నేర్చుకున్నాం ఈరోజు ఎనభై ఆరవ శ్లోకం నుండి తొంభైవ శ్లోకం వరకు నేర్చుకుందాం ఎనభై ఆరో శ్లోకం సువర్ణ బిందు సువర్ణ బిందు రక్షోభ్యక్షోభ సర్వ వాఘీశ్వర ఈశ్వరహా మహాహ్రథో మహాగర్తో महाभूतो महाभूतो महानिधिहि महानिधिहि सुवर्णबिन्दु सुवर्णबिन्दु रक्षोभ्यः रक्षोभ्यः सर्वः सर्वः वागीश्वरः महाभूतो महाभूतो न्दुरक्षोभ्य सुवर्णबिन्दुरक्षोभ्य सर्ववागीश्वरेश्वरः सर्ववागीश्वरेश्वरः सर्ववागीश्वरः महाभूतो महानिधिः महानिधिः सुवर्णबिन्दुरक्षोभ्य सुवर्णबिन्दुरक्षोभ्य

महाह्रदो महागर्तो महाभूतो महानिधिः महाभूतो महानिधिः सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः सुवर्णबिन्दु रक्षोभ्यः सर्ववागीश्वरेश्वरः మహాహ్రదో మహాగర్తో మహాభూతో మహానిధిగర్ ఎనభై ఏడో శ్లోకం కుంద కుంద పర్జన్య పవన నిలహ అమృతాంశో అమృతాంశో अमृतवपुः अमृतवपु सर्वज्ञ सर्वज्ञ सर्वतोमुखः सर्वतोमुखः कुमुद कुमुद कुन्दर कुन्दर कुन्दः कुन्दः पर्जन्य पर्जन्य पावनो निलः पावनो निलः अमृतांशो अमृतांसो अमृतवपुः अमृतवपुः सर्वज्ञ सर्वज्ञ सर्वतो मुखा सर्वतो मुखा कुमुदा कुमुदा कुंदरा कुंदरा कुंदा कुंदा पर्जन्या पर्जन्या पावनो निलहा पावनो निलहा अमृतांशो अमृतांशो अमृतावपु अमृतावपु सर्वज्ञ सर्वज्ञ सर्वतो मुखा सर्वतो मुखा कुमुदा कुमुदा कुंदर कुंदर कुंद कुंदमृताशो अमृताशो अमृतावपु अमृतावपु सर्वज्ञ सर्वज्ञ सर्वतो मुखा मुख कुद कुंदर कुंद कुमुद कुंदर कुंद पर्जन्य निलहा पर्जन्य पावनो नील अमृतां अमृताशो अमृतवपु सर्वज्ञ सर्वतो मुख कुद सर्वतो कुंद कुमुद कुंदर कुंद पजन्य पावन निल पजन्य पावनो अमृतां अमृता अमृतवपु मृतांसो अमृतवान् सर्वज्ञः सर्वतोमुखः सर्वज्ञः सर्वतोमुखः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो निलः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो निलः अमृतांसो अमृतवपुः सर्वज्ञः सर्वतोमुकः अमृतांसो अमृतवपुः सर्वज्ञः सर्वतोमुखः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो निलः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो निलः अमृतां सो अमृतवपु सर्वज्ञ सर्वतो मुखः अमृतां सो अमृतवपु सर्वज्ञ सर्वतो मुखः 88 वां श्लोकं सुलाभ सुलाभ सुव्रत सुव्रत सिद्धा सिद्धा सत्रजित सत्रजित सत्रतापनः सत्रतापनः ज्ञग्रोधो ज्ञग्रोधो

ध्र निषूदन सु शत्रुजिशत्रुतापन शत्रुजिशत्रुतापन न्यक्रोधो दुमस्वेत्थ चाणूरान्ध्रनिषूदनः चाणूरान्ध्रनिषूदनः सुलभ सुव्रतः सिद्ध सुलभ सुव्रतः सिद्ध शत्रुजिच्छत्रुतापनः शत्रुजिच्छत्रुतापनः न्यग्रोधोऽधुम् वरोस्वत्थ चाणोरान्ध्रनिषूदनः चाणोरान्ध्रनिषूदनः सुलभस् सुव्रतः सिद्धः शत्रुजिच्छत्रुतापनः सुलभः सु सिद्धः शत्रुजिच्छत्रुतापनः न्यग्रोधोदुम्बरोस्वत्थ चाणोरान्ध्रनिषूदनः न्यग्रोधोऽम्बरोस्वत्थ चाणुरान्ध्रनिषूदनः सुलभ सुव्रतः सिद्धः शत्रुजिच्छत्रुतापनः सुलभ सुव्रतः सिद्धः शत्रुजिच्छत्रुतापनः न्यग्रोधोऽम्बरोस्वत्थचाणोरान्ध्रनिषूदनः चाणूरान्ध्रनिषूदः एकं सहस्रार्चिः सहस्रार्चि सप्तजिह्वा सप्तैथा सप्तैथा सप्तवाहनः सप्तवाहनः अमूर्ति अमूर्ति अनघो अनघो अचिंत्यो अचिंत्यो भयकृत भयकृत भयनाशन भयनाशन सहस्राचि सहस्राचि सप्तजिह्वा सप्तजिह्वा सप्तैथा सप्तैथा सप्तवाहनः सप्तवाहनः अमूर्ति अमूर्ति नघो अचिन्त अचिन्तो भयकृद भयकृद भयनाशन भयनाशन सहस्राचिप्त सहस्राचि सप्त सप्तथा सप्तवाहन सप्तथ था सप्तवाहन अमूर्तिरन घोचिन्तो अमूर्तिरन घोचित भयृदभन भयकृद्भयनाशन सहस्राठी सिहवा सहस्राचिसिप्तथ सहन सप्तथा सत्तवाहन अमूर्तिरन घोचिन्त अमूर्तिरन खोचितो भयकृदयन भयृद्भयनाशन सहस्राचिश सतिवा सत्तता सहन सहस्राचिश्तिवा सप्तता सप्तवाहन अमूर्तिरन गोचितो भयृद्भ्भयनाशन अमूर्तिर घोचिन्त सहस्राचि सप्त जिह्व सप्तता सप्तवाहन सप्तजिह्वा सप्त जिह्व सप्तता सप्तवाहन अमूर्तिरनघो चिंत्यो भयकृद भयनाशन अमूर्तिरण घो चिंत्यो तम भय श्लोक अणुर् अणुर् बृहत् बृहत् कृश कृश स्थूलो स्थूलो

నిర్గుణో మహాన్ నిర్గుణో మహా అధృత అధృత స్వధృత స్వధృత స్వాస్వాస్ ప్రాగంశ రాశో వంశవర్ధన వంశవర్ధన అనుబృహత్ూల అనుర్బృహత్ గుణభృన్ నిర్గుణో మహాన్ గుణభృన్ నిర్గుణో మహాన్ అధృత స్వధృత స్వాస్య अधतस्व धृतस्वास्थ्य प्रग्व श्योवर्धन प्रग्वश्योवशन अणुबृहत्शस्थूलो अणुर्बृह स्थूलो गुण भृ निर्गुण महा गुण भ्रिर्गुण महातस्वृतस्वास्थ्य अधतस्व धृतस्वास्थ्य प्राग्वं सोवं सवर्धनः प्राग्वं सोवं सवर्धनः अणुर्बृहत् कृशस्थूलो गुणभृन्निर्गुणो महान् अणुर्बृहत् कृशस्थूलो गुणभृन्निर्गुणो महान् अधृतस्वधृतस्वास्य प्राग्वं सोवं सवर्धनः अधृतस्वधृतस्वास्त्य ं सोवं स वर्धनः अणुद्बृहत् गुणभृन्निर्गुणो महान् अणुर्बृहत् कृशस्थूलो गुणभृन्निर्गुणो महान् अधृतस्वधृतस्वास्यः प्राग्वं सोवं स वर्धनः अधृतस्वधृतस्वास्त्यः प्राग्वं सोवंश वर्धनः

सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महाह्रदो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनोऽनिलः अमृतांशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभ सुव्रतः सिद्धः शत्रुजिच्छत्रुतापनः न्यग्रोधो दुम्बरोस्वेत्थ चाणूरान्ध्रनिषूदनः सहस्रार्चिर्सप्तजिह्व सप्तैथसप्तवाहनः अमूर्तिरनघोचिन्त्यो भयकृद्भयनाशनः अनुद्बृहत्कृषिस्थूलो गुणभृन्निर्गुणो महान् స్వధృత స్వాస్య ఈరోజు మనం తొంభైవ శ్లోకం వరకు నేర్చుకోవడం జరిగింది రేపు తొంభై ఒకటవ శ్లోకం నుండి తొంభై ఐదవ శ్లోకం వరకు నేర్చుకుందాం వాసుదేవ